श्रीमन्नारायणीयं दशकं 90 वृकभृगुमुनिमोहिन्यम्बरीशादिवृत्ते श्वैतवहि महत्त्वं सर्वशर्वादिजैत्रम् स्थितमिह परमात्मन्निष्कलार्वागभिन्नम् किमपि यदवभातं तद्धि रूपं तवैव मूर्तित्रयेश्वर सदा शिवपञ्चकं यत् प्राहुस्परात्मवपुरेव सदा शिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे तत्रापि सात्विकतनु तव विष्णुमाहुः धाता तु सत्त्वविरलो रघुसैव पूर्णः सत्त्वोत्कटत्वमपि चास्ति तमो विकारचेष्टादिकं च तव शङ्करनाम्नि मूर्तौ तञ्च त्रिमूर्त्यतिगतं परपुरुषं त्वाम् शर्वात्मनापि खलु सर्वमयत्वहेतोः शंस्यन्तु वासनविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम् श्रीशङ्करोऽपि भगवान् सकलेषु तावत् त्वामेव मानयति यो न हि पक्षपाती त्वन्निष्ठमेव स हि नाम सहस्रकादि व्याख्याद्भवत्स्तुतिपरश्च गतिं गतोऽन्ते मूर्तित्रयातिगमुवाच च मन्त्रशास्त्रस्यादौ कलाय सुषमम् सकलेश्वरं त्वाम् ध्यानं च निष्कलमसौ प्रणवे खलु त्वामेव तत्र सकलं निजगादनान्यम् समस्तसारे च पुराणसङ्ग्रहे विसंशयं त्वं महिमैव वर्ण्यते त्रिमूर्तियुक् सत्यपदत्रिभागतः परं पदं ते कथितं न शूलिनः यद्ब्राह्मकल्प इह भागवतद्वितीय स्कन्धोदितं वपुरणाकृतमीशधात्रे तस्यैव नाम हरिशर्वमुखं जगाद श्रीमाधव शिवपरोऽपि पुराणसारे ये स्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं विदृढयैव तदीयभक्त्या व्यासोहितेन कृतवानधिकारी हेतोः स्कान्दादिकेषु तव हानिवचोऽर्थवादैः भूतार्थकीर्तिरनुवादविरुद्धवादौ त्रेधार्थवादगतयः खलु रोचनार्थाः स्कान्दादिकेषु बहवोऽत्र विरुद्धवादाः त्वत्तामसत्त्वपरिभूत्युपशिक्षणाद्याः यत्किञ्चिदप्यविदुषापि विभो मयोक्तम् तन्मन्त्रशास्त्रवचनाद्यभिदृष्टमेव व्यासोक्तिसारमय भागवतोपगीता क्लेशान् विधूय कुरु भक्तिभरं परात्मन् श्रीहरये नमः।